अथ श्रीसूतसंहितायाम् तृतीयम् मुक्तिखण्डम् प्रथमोऽध्यायः सौम्यम् महेश्वरम् साक्षात् सत्यविज्ञानमद्वयम् वन्दे संसाररोगस्य भेषजम् परमम् मुदा यस्य शक्तिरुमा देवी जगन्मातात्रयी मयी तमहं शङ्करम् वन्दे महामायानिवृत्तये यस्य विघ्नेश्वरः श्रीमान् पुत्रः स्कन्दश्च वीर्यवान् तं नमामि महादेवम् सर्वदेव नमस्कृतम् यस्य प्रसादलेशस्य लेशलेशलवांशगम् लब्ध्वा मुक्तो भवेज्जन्तुस्तम् वन्दे परमेश्वरम् यस्य लिङ्गार्चनेनैव व्यासः सर्वार्थवित्तमः अभवत्तम् महेशानम् प्रणमामि घृणानिधिम् यस्य मायामयम् सर्वम् जगदीक्षणपूर्वकम् तम् वन्दे शिवमीशानम् तेजोराशिमुमापतिम् यः समस्तस्य लोकस्य चेतनस्य च साक्षी सर्वान्तरः शम्भुस्तं वन्दे साम्बमीश्वरम् यं विशिष्टा जनाः शान्ता वेदान्तश्रवणादिना जानन्त्यात्मतया वन्दे तमहं सत्यचित्सुखम् हरभक्तो हिरण्याक्षः शैवपूजापरायणः अम्बिकाचरणस्नेह ईश्वराङ्घ्रिपरायणः क्लान्तः हा, क्लेशहरः हा, क्लीव ईशपूजापरायणः ॐकारवल्लभो लुब्धो लोलुपो लोललोचनः महाप्राज्ञो महाधीमान् महाबाहुर्महोदरः शक्तिमान् शक्तिदः शङ्कुः शङ्कुकर्णः शनैश्चरः भगवान् भग्नपापश्च भवो भवभयापह भग्नदर्पो भवप्रीतो भागज्ञो भङ्गुराशुभः अग्निवर्णो जपावर्णो बन्धूककुसुमच्छभिः विरक्तो विरजो विद्वान् वेदपारायणे रतः समचित्तः समग्रीवः समलोष्टास्मकाञ्चनः शाकाशीफलमूलाशी शत्रुमित्रविवर्जितः कालरूपः कलामाली कालतत्त्वविशारदः अणिमाण्डो मुनिश्रेष्ठः सोमनाथः प्रियः सुधीः वेदविद्वेदविन्मुख्यो वेद विद्वत्पादपरायणः विशालहृदयो विश्वो विश्ववान् विश्ववान्विश्वदण्डधृत् पवित्रः परमः पङ्गुः पङ्कजारुणलोचनः लम्बकर्णो महातेजा लम्ब पिङ्गजटाधरः ग्राह्यायणसुतो ग्रीष्मो ग्राहभङ्गपरायणः लोकाक्षितनयोद्भूतो लोकयात्रापरायणः जैगीषव्यस्य पुत्रस्य प्रातः स्नायी जितेन्द्रियः वत्सपुत्रो मुनिश्रेष्ठ वंशकाण्डप्रभो मुनिः ऊर्ध्वरेता उमा भक्तो रुद्रभक्तश्च वल्कली आश्वलायनसूनुश्च ब्रह्मविद्यारतो रतो मुनिः मुकुन्दो मोचको मुख्यो मुसलीमूलकारणः सर्वज्ञः सर्ववित् सर्वः सर्वप्राणिहिते रतः अत्युग्रोऽतिप्रसन्नश्च प्रमाणज्ञानवर्धकः आरुणेयो महावीर आरुण्युपनिषत्परः आत्मविद्यारतः श्रीमान्श्वेताश्वतरपुत्रकः श्वेताश्वतरशाखायाः श्वेताश्वतर श्रद्धयैव प्रवर्तकः शतरुद्रसमाख्यश्च शतरुद्रियभक्तिमान् पञ्चप्रस्थानहेतुज्ञः श्रीमत्पञ्चाक्षरप्रियः शिवसङ्कल्पभक्तश्च शिवसूक्तप्रवर्तकः लिङ्गसूक्तप्रियः साक्षात् कैवल्योपनिषत्प्रियः जावालाध्ययनध्वस्तपापपञ्जरसुन्दरः पुराणः पुण्यकर्मा च पुरुषार्थप्रवर्तकः मैत्रायणश्रुतिष्णेही महामैत्रायणो मुनिः बाष्कलाध्ययनप्रीतः शाकलाध्ययने रतः सर्वशाखारतः श्रीमान् सङ्गमादिमहर्षयः द्विसप्ततिसहस्राणि सः द्वादशसङ्ख्यया सर्वे शमदमोपेताः शिवभक्तिपरायणाः अग्निरित्यादिभिर्मन्त्रैर्भस्मोद्धूलितविग्रहाः रुद्राक्षमालाभरणास्त्रिपुण्डाङ्कितमस्तका लिङ्गार्चनपरा नित्यम् शम्भोरमित तेजसः सत्रावसाने सम्भूय मेरुपार्श्वे विचक्षणाः परस्परम् समालोच्य श्रद्धया सुचिरं बुधाः मुक्तिं मुक्तेरुपायम् च मोचकं मोचकप्रदम् तपश्चेरुर्महाधीराः शङ्करम् प्रतिसादरम् प्रसादादेवरुद्रस्य शिवस्य परमात्मनः व्यासशिष्यो सूतः पौराणिकोत्तमः आविर्बभूव सर्वज्ञस्तेषाम् मध्ये महात्मनाम् मुनयश्च महात्मानमागतम् रोमहर्षणम् दृष्ट्वोत्थायाति सम्भ्रान्ताः सन्तुष्टा गद्गदस्वराः प्रणम्य बहुशो भक्त्या दण्डवत् पृथिवीतले पादप्रक्षालनाद्यैश्च श्रद्धया राध्यसत्वरम् समाश्वास्य चिरम् कालम् प्रसन्नं करुणानिधिं सर्वज्ञं सर्वजन्तूनां निश्चितार्थप्रदायिनं पप्रच्छुः परमां मुक्तिम् मुक्त्युपायं च मोचकम् मोचकप्रदमन्यच्च विनयेन सह द्विजाः श्रुत्वा मुनीनाम् तद्वाक्यम् लोकानाम् हितमुत्तमम् सूतः पौराणिकः श्रीमान् ध्यात्वा साम्बम् त्र्यम्बकम् वेदव्यासम् च वेदार्थ परिज्ञानवताम्बरम् दण्डवद्भूमौ भक्त्या परवशः पुनः वक्तुमारभते सर्वम् सर्वभूतहिते रतः इति श्रीस्कन्दपुराणे सूतसंहितायां मुक्तिखण्डे मुक्तिमुक्त्युपायमोचकमोचकप्रद चतुर्विधप्रश्ननिरूपणं नाम प्रथमोऽध्यायः अथ द्वितीयोऽध्यायः सूतौ उवाच शृणुध्वम् वेदविन्मुख्याः श्रद्धया सह सुब्रताः पुरा नारायणः श्रीमान् रतः किरीटकेयूरधरो रत्नकुण्डलमण्डितः पीतवासाविशालाक्षः शङ्खचक्रगदाधरः कुन्देन्दुसदृशाकारः सर्वाभरणभूषितः उपास्यमानो मुनिभिर्देवगन्धर्वराक्षसैः श्रीमदुत्तरकैलाशं पर्वतं पर्वतोत्तमम् स्मरणादेव सर्वस्य पापस्य तु विनाशकम् अनेकजन्मसंसिद्धैः श्रौतस्मार्तपरायणैः शिवभक्तैर्महाप्राज्ञैरेव प्राप्यं महत्तरम् अवैदिकैश्च पापिष्ठैर्वेदनिन्दापरैरपि देवतादूषकैरन्यैरप्राप्यमतिशोभनम् अनेककोटिभिः कल्पैर्मया मद्गुरुणाथवा ब्रह्मनारायणाभ्याम् वा न शक्यं वर्णितुम् बुधैः प्राप्य महाविष्णुं सर्वलोकेश्वरो हरिः ततापपरमम् घोरं तपः सम्वत्सरत्रयम् ततः प्रसन्नो भगवान्भवो भक्तहितेरतः सर्वलोकजगत्सृष्टिस्थितिनाशस्य कारणम् सर्वज्ञः सर्ववित्साक्षी सर्वस्य जगतः सदा परमार्थपरानन्दः परज्ञानघनाद्वयः शिवः शम्भुर्महादेवो रुद्रो ब्रह्ममहेश्वरः स्थाणुः पशुपतिर्विष्णुरीश ईशान ईश्वरः परमात्मा परः पारः पुरुषः परमेश्वरः पुराणः परमः पूर्णस्तत्त्वम् काष्ठा परा गतिः पतिर्देवो हरो हर्ता भर्ता स्रष्टा पुरातनः महाग्रीवो महाधारः अत्ताविश्वाधिकः प्रभुः महर्षिर्भूतपालोऽग्निराकाशो हरिरव्ययः प्राणो ज्योतिः पुमान् भीमः अन्तरयामि सनातनः अक्षरो दहरः साक्षादपरोक्षः स्वयं प्रभू असङ्ग आत्मा निर्द्वन्द्वः प्रत्यगात्मादिसङ्गितः उमासहायो भगवान् नीलकण्ठस्त्रिलोचनः ब्रह्मणा विष्णुना चैव रुद्रेणापि सदा हृदि उपास्यमानः सर्वात्मा सर्ववस्तुविवर्जितः कृपया केवलं विष्णुं विश्वमूर्तिर्वृषध्वजः अनुगृह्याब्रवीद् विप्रा देवो मधुरया गिरा किमर्थं तप्तवान् विष्णो महाघोरं तपश्चिरम् अत्यन्तं प्रीतवानस्मि तव तद्वद मेनघ इत्युक्तः शङ्करेणासौ विष्णुर्विश्वजगन्मयः प्रदक्षिणत्रयम् कृत्वा दण्डवत् पृथिवीतले प्रणम्य बहुशः श्रीमान् भक्त्या परवशो हरिः साम्बं शैवम् परानन्दसमुद्रम् पुरुषोत्तमः नेत्राभ्यामागलं पीत्वा कञ्चित्कालम् द्विजर्षभाः प्रमत्तः शङ्करादन्यम् न किञ्चिद् ततः प्रबुद्धो भगवान् प्रसन्नः कमलेक्षणः अपृच्छद्देवमीशानम् कृपामूर्तिं जगत्पतिम् विष्णुरुवाच भगवन् भूतभव्यज्ञ भवानी सख शङ्कर मुक्तिं मुक्तेरुपायं च मोचकं मोचकप्रदम् तथैवान्यच्च मे ब्रूहि श्रद्दधानस्य शङ्कर सूतौ उवाच एवम् पृष्टो महादेवो विष्णुना विश्वयोनिना विलोक्यदेवी माह्लादादम्बिका मखिलेश्वरीम् प्रहस्य भवानी सहितो हरः प्राह सर्वामरेशानो विष्णवे मुनिसत्तमाः ईश्वर उवाच भद्रम् भद्रम् महाविष्णो त्वया पृष्टम् जगद्धितम् वदामि सङ्ग्रहेणाहं तच्छृणु श्रद्धया सह बहुधा श्रूयते मुक्तिर्वेदान्तेषु विचक्षणा एका सा लोक्यरूपोक्ता द्वितीया कमलेक्षणा सामीप्यरूपा सारूप्या तृतीया पुरुषोत्तमा अन्या सायुज्यरूपोक्ता सुखदुःखविवर्जिता षड्भावविक्रियाहीना शुभाशुभविवर्जिता सर्वद्वन्द्वविनिर्मुक्ता सत्यविज्ञानरूपिणी केवलं ब्रह्मरूपोक्ता सर्वदा सुखलक्षणा न हेयानाप्युपादेया सर्वसम्बन्धवर्जिता न दृष्टा न श्रुता विष्णो न चास्वाद्या न तर्किता सर्वावरणनिर्मुक्ता न विज्ञेया निराश्रया वाच्यवाचकनिर्मुक्ता लक्ष्यलक्षणवर्जिता सर्वेषां प्राणिनां साक्षादात्मभूता स्वयम् प्रभा प्रतिबन्धविनिर्मुक्ता सर्वदा परमार्थतः तु प्रतिबद्धा स्वमायया एषैव परमा मुक्तिः प्रोक्ता वेदार्थवेदिभिः अन्याश्च मुक्तयः सर्वा अवराः परिकीर्तिताः जन्मनाशाभिभूताश्च तारतम्येन संस्थिताः स्पर्धयोपहता नित्यम् परतन्त्राश्च सर्वदा सुखोत्तरा अपि श्रेष्ठा दुःखमिश्राश्च सर्वदा एताश्च मुक्तयोऽन्येषाम् केषाञ्चिदधिकारिणाम् विश्रान्ति भूमयः साक्षान्मुक्तेः प्रोक्ताः क्रमेण वै अत्यन्तशुद्धचित्तानाम् नृणामेताभिमुक्तयः भवन्ति विष्णो भोगार्थम् स्वर्गवत्ताश्च नश्वराः एताश्च बहुधा भिन्ना पङ्कजलोचना काश्चिच्छङ्करसारूप्यरूपाः प्रोक्ता विमुक्तयः काश्चिन्मुकुन्दसारूप्यरूपाः काश्चिज्जनार्दना ब्रह्मसारूप्यरूपाश्च तथा काश्चिद्विमुक्तयः ब्रह्मविष्णुमहेशानामर्वाग्रूपसमाः स्मृताः काश्चित्सदाशिवादीनां रूपेण सदृशा हरे विष्णो, मुक्तयः परिकीर्तिताः काश्चिच्छङ्करसामीप्यरूपाः प्रोक्ता विमुक्तयः विष्णुसामीप्यरूपाश्च काश्चिद्विष्णो विमुक्तयः ब्रह्मसामीप्यरूपाश्च तथा काश्चिद्विमुक्तयः विभूतिरूपसामीप्यरूपा ज्ञेया विमुक्तयः शिवसालोक्यरूपाश्च प्रोक्ताः विमुक्तयः विष्णुसालोक्यरूपाश्च काश्चिद्विष्णो विमुक्तयः ब्रह्मसालोक्यरूपाश्च तथा तेषाम् जनार्दना विभूतिरूपसालोक्यरूपा ज्ञेया विमुक्तयः एवम् बहुविधा ज्ञेया मुक्तयः पुरुषोत्तमा एता स्वशुद्धचित्तानामिच्छा नित्यम् प्रजायते नृणाम्बिशुद्धचित्तानाम् क्रममुक्तौ जनार्दन वाञ्छा विजायते तेषाम् सिध्यत्येव परा गतिः प्रसादादेव मे हरे इच्छासायुज्यरूपायाम् मुक्तौ सम्यग् विजायते साक्षात्प्रसादहीनानां मुक्तौ नेच्छा विजायते वेदमार्गैकनिष्ठानां मद्भक्तानां महात्मनाम् श्रद्धा प्रवृत्तिपर्यन्ता साक्षान्मुक्तौ विजायते सायुज्यरूपा परमा मुक्तिर्जीवपरात्मनोः पारमार्थिकतादात्म्यरूपाप्यज्ञान मुमुक्षोर्व्यज्यते सम्यगिति वेदान्तनिर्णयः यस्य स्वभावभूतेयम् मुक्तिः साक्षात्पराहरे अभिव्यक्ता स एवाहमिति मे निश्चिता मतिः यस्य मुक्तिरभिव्यक्ता स्वात्मसर्वार्थवेदिनी तस्य प्रारब्धकर्मान्तम् जीवन्मुक्तिः प्रकीर्तिता स्वतः सिद्धात्मभूताया मुक्तेरज्ञानहानतः अभिव्यक्तैर्महाविष्णो बद्धत्वं दग्धवस्त्रवत् प्रपञ्चस्य प्रतीतत्वाज्जीवनम् पुरुषोत्तमा फलोपभोगात् प्रारब्धकर्मणः संक्षये हरे प्रतिभासो निवर्तेत प्रपञ्चस्य न संशयः यस्य दृश्यप्रपञ्चस्य प्रतिभासोऽपि केशव निवृत्तः स्वप्नवत्सोयं मुक्त एव न संशयः भूतपूर्वानुसन्धानान्मुक्त इत्युच्यते मया स न मुक्तो न ना बद्धश्च न मुमुक्षुर्न चापरः य एव मात्मनात्मानम् सुदृढं वेदकेशव स एव परमज्ञानी नेतरो माययावृतः एवं जानामि सुदृढ मितियो वेत्ति कश्चन स मूढ एव सन्देहो नास्ति विज्ञानवञ्चकः मुक्तिस्वभावो वेदान्तैर्मया च परिभाषितुम् अशक्यः स्वानुभूत्या च मौनमेवात्र युज्यते मुक्तिरुक्ता मया विष्णो महत्या श्रद्धया तव त्वमपि श्रद्धया विद्धि श्रेयसे भूयसे सदा सूतौ उवाच एवम् निशम्य भगवान् विष्णुर्वेदार्थमुत्तमम् सर्वज्ञं सर्वभूतेशम् सर्वभूतप्रिये रतम् प्रदक्षिणत्रयम् कृत्वा भवानीसहितं हरम् प्रणम्य दण्डवद्भक्त्या भवम् भवहरं हरम् शिवम् स्तोत्रैः स्तुत्वा महादेवं पूजयामास सुब्रताः इति श्रीस्कन्दपुराणे सूतसंहितायाम् मुक्तिखण्डे मुक्तिभेदकथनं नाम द्वितीयोऽध्यायः